दण्डवारिता जगद्गुरूणामिति तां गुरोर्गिरं जनः समस्त विननन्दसुस्मिताम् प्राज्ञैर्महापुरुष सर्वलक्षणैः सम्पन्नदेहो अयमितीरिते प्रभो परे परस्याप्यतीपेन तादृश स्विग्मूत्र संशंसन मत्र चक्रिरे स्तिग्दूषणानि प्रतिपादयच्चलं सम्पूर्णसख्ये सङ्ख्येस्यतो लक्ष्माशास्त्रतः तद्दण्डसङ्कण्ठनसंस्रवं यदा तदक्षमोऽसौ प्रकृतिर्हि सताम सा सताम स्वास्नात्वार्ततीर्थे स्वचिरेण कन्यकातीर्थे सुतीर्थे सुखतीर्थाप्लुतः समुद्रसेतौ च निमज्य विष्णवे श्री रामनाथाय नमश्चकार सः तमाव्रजन्तं यतिवेशधारिणं दण्डं प्रकाश्येषः सन्नभाषत खण्ड्ये तदण्डो यदि चण्डनत्वया त्वं षण्डको पण्डितवन्द्यभागिति लज्जानतस्वार्थमतार्था यन्नसन् उपैक्ष तासो द्विजनायकैस्तदानन्दयन्तं वदनेन्दुना जगतो तं द्वेष्टिकः प्राज्ञमिहेति वादिभिः या प्रसक्तपरिषत्सु पौरुषैः विद्याविदग्धैर्विविधैः समागमे सतासुतासु प्रतिपादिभासुरो विद्यासु विद्याधिपतिर्जिगायतान्